मयाध्यक्षेण प्रकृतिः मयाध्यक्षेण प्रकृतिः मयाध्यक्षेण प्रकृतिः सूयते सचराचरं सूयते सचराचरं सूयते सचराचरं हेतुनानेन कौन्तेय हेतुनानेन कौन्तेय हेतुनानेन कौन्तेय जगद्विपरिवर्तते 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 मयाध्यक्षेण प्रकृतिः सूयते सचराचरं मयाध्यक्षेण प्रकृतिः सूयते सचराचरं मयाध्यक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते हेतुनानेन कौन्तेय जगद्विपरिवर्तते हेतुनानेन कौन्तेय जगद्विपरिवर्तते मयाध्यक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते मयाध्यक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते मयाध्यक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते।